ऋणमोचन नृसिंहस्तोत्रम्। ध्यानं वागीसायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं नृसिंहमहं भजे। अथ स्तोत्रम्। देवदा कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। आन्ध्रमालाधरं शङ्खचक्राजायुधधारिणं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं शत्रुजविषनाशनं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिक्तन्दिभयनाशनं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरवितारिणं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहपीडितानां भक्तानामभयप्रदं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसंजगम् अनृणी जायते सत्यो धनं शीघ्रम् अवाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमितं सदा। इति श्री नृसिंहपुराणे ऋणमोचन नृसिंहस्तोत्रम्।